Hi friends, Kamla Shanmugam welcomes you all to her new channel, Kamla's channel. This channel is all about Sanskrit. So let's start with the introduction to Sanskrit language. Sanskrit is a God's language. So, Devasya Bhasha Sanskritam. प्राचीनभारतस्य भाषा संस्कृतं शुद्धतमरूपा भाषा संस्कृतं न केवलं भारतस्य अपि तु सम्पूर्णस्य विश्वस्य प्रभावशालिनः भाषासु इति मन्यते। भारते विश्वस्य इतिहासे च महत्त्वं योगदानं च अप्रमेयम् अमूल्यम् अस्ति। सहस्रवर्षेभ्यः राजनीतिः प्रशासनं विवाहः परिवारः धर्मः अध्यात्मः देवः काव्यः इत्यादिषु विविधविषयेषु एषा भाषा प्रफुल्लिता अस्ति। अनेके महान् विद्वांसः शिक्षित्वा भाषायाः वर्धमानस्य कदस्य कृते योगदानं दत्तवन्तः। अद्यत्वे सामान्यजनभाषायाः विपरीतम् आसीत्। देशे हि प्रायः सर्वे संस्कृतं वक्तुं समर्थाः आसीत्। अतः कथम् आरब्धं, कथं भारतम् आगतम् एकवारम् अवलोक्य संस्कृतस्य इतिहासः। संस्कृतशब्दस्य अनेके अर्थाः सन्ति। ये सन्ति सिद्धं, सम्पूर्णतया निर्मितं, संयुक्तम् इति। संस्कृतभाषा ग्रीक लैटिन् भाषायाः सह अतीव सदृशी दृश्यते। अतः केषाञ्चन विद्वांसय मतम् आसीत् यत् ते सर्वे एकस्मात् भाषायाः निष्पन्नाः इति। यत् सत्यं नासीत्। तेषु बहवः सादृश्याः सन्ति इति स्वीकृत्य तेषां भेदं दर्शयन्तः प्रमाणानि बहु सन्ति। परन्तु संस्कृतस्य उत्पत्तिविषये एकः काल्पनिकः सिद्धान्तः अस्ति यत् ग्रीक लैटिन् सहितं संस्कृतस्य उत्पत्तिः एकस्मात् भाषायाः एवम् अभवत् तया तेभ्यः सर्वथा भिन्नाः आसीत् इदम्। यत् संस्कृतस्य ग्रीक लैटिन् सहितं एकस्मात् भाषायाः उत्पत्तिः अभवत् या तेभ्यः सर्वथा भिन्नाः आसीत्। यूरो एशियन् द्वारेण भारतं प्राप्तं दक्षिणभारतस्य द्रविडभाषायाः सह अन्तरक्रियाः च अभवत्। अतः अन्तरक्रियायाः परिणामेन संस्कृतस्य निर्माणं जातं। पूर्वसंस्कृतभाषा वेदानां निर्माणार्थम् अन्येषां च बहूनां पौराणिककथानां धार्मिकाध्यात्मिकग्रन्थानां च निर्माणार्थं प्रयुक्ताः आसीत्। वैदिकसंस्कृतम् इति अपि प्रसिद्धम् अस्ति। परन्तु पञ्चशताब्द्याः समीपे ईपू पाणिनि इति नामकः पुरुषः भाषायाः परिवर्तनं कृत्वा जनसमूहे लोकप्रियतां कृतवान्। यत् सामान्यसंस्कृतम् इति उच्यते, यत् वयं शिक्षितुं प्रवृत्ताः स्म। अतः संस्कृतनाम्ना एतां पवित्रं बौद्धिकं च घटनां विद्यायाः एतां यात्राम् आरभेम। संस्कृतं सर्वासु भाषाणां जननी इति मन्यते। यतोहि आङ्ग्ल, लैटिन्, ग्रीक सहिता विश्वस्य अनेकाः भाषाः संस्कृतात् शब्दान् व्याकरणनियमानं च उधारं गृहीतवन्तः। भारतीयभाषाणां विकासे अपि अस्याः भाषायाः गहनं प्रभावः अभवत्। एतादृशा यथा हिन्दी, बङ्ग्ला, तमिळ्। Hope you like my channel.
Do support my channel by hitting the like button and subscribe.